नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। कार्याधिकरणम्। इदानीं क्वचित् ब्रह्मप्राप्तौ गतिः श्रूयते। इतः पूर्वं प्रतिपादितं खलु जीव नाम तत्र प्रतिषेधाधिकरणम् इति पूर्वम् आगतं। तत्र जीवात् प्राणादीनाम् प्रतिषेधः क्रियते वा शरीरात् प्राणानाम् उत्क्रान्तिप्रतिषेधः क्रियते वा इति विचारं कृत्वा तत्र देहादेव उत्क्रान्तिप्रतिषेधः न देहिनः उत्क्रान्तिप्रतिषेधः इति सिद्धान्तः कृतः। तस्य फलं किम् इत्युक्तौ देहिनः उत्क्रान्तिप्रतिषेधश्चेत् प्राणैः सह इव नाम प्राणादयः जीवेन सहैव नाम सन्निधाने एव तिष्ठन्ति। नाम जीवः प्राणोपाधिकः एव तिष्ठति। मुक्त्यनन्तरमपि जीवः प्राणोपाधिकः एव तिष्ठति। एवञ्च प्राणोपाधिकस्य तस्य जीवस्य उत्क्रान्त्यादिकम् उपपद्यते इत्यादिकं तत्र पूर्वपक्षे फलं। तथा नास्ति। शरीरादुत्क्रान्तिप्रतिषेधः एवञ्च जीवस्य उत्क्रान्तिर्नास्ति इति पूर्वमेव उक्तम्। नाम प्रथमे पादे एव जीवस्य उत्क्रान्तिर्नास्ति इति किञ्चित् प्राणोत्क्रान्तिप्रतिषेध रूपेण विचार्य जीवस्य उत्क्रान्तिप्रतिषेधः तत्र प्रदर्शितः। इदानीं पुनः तत्र आशंका आगता। क्वचित् ब्रह्मप्राप्तौ गतिः श्रूयते। गमनपूर्वकं ब्रह्मप्राप्तिः इति क्वचित् उपनिषत्सु श्रूयते। इदानीं कथम् उत्क्रान्तिः नास्ति? उत्क्रान्त्यभावे गतिरपि वक्तुं न शक्यते। तर्हि इदानीं क्वचित् गतिः श्रूयते इति कृत्वा इतरेषामिव अज्ञानिनामिव ज्ञानिनामपि ब्रह्मप्राप्तौ गतिर्वक्तव्या, गत्यर्थम् उत्क्रान्तिरपि वक्तव्या इति सः विचारः पुनः आगतः। इदानीं तद्विषये किञ्चित् पश्यामः। तं विषयं कार्यं बादरिरस्य गत्युपपत्तेः इति अस्य सिद्धान्तेनैव तावदत्र उपक्रमः। तत्र पश्यतु। स एनान् ब्रह्म गमयति इत्यत्र विचिकित्स्यते। पूर्वमागतं खलु मार्गः प्रतिपादितः। प्रतिपादनानन्तरम् अन्ते अमानवाः केचन पुरुषाः सन्ति। ते एनान् ब्रह्म गमयति इति तत्र प्रतिपादितं। तर्हि इदानीं ब्रह्म गमयति इत्युक्तौ तत्र गतिर्वर्तते इति आगतं। एवञ्च ब्रह्मप्राप्तौ गतिर्वर्तते। स एनान् ब्रह्म गमयति इत्यत्र विचिकित्स्यते। किं कार्यम् अपरं ब्रह्म गमयति आहोस्वित् परमेव अविकृतं मुख्यं ब्रह्म इति तत्र विचिकित्सा संशयः। अवगतं खलु? नाम कार्यब्रह्म प्राप्तिः तत्र उच्यते वा परब्रह्म प्राप्तिरेव उच्यते वा इति तत्र संशयः। कुतः संशयः? ब्रह्मशब्दप्रयोगात् संशयः आगतः। गतिश्रुतेश्च तत्र कार्यमेव सगुणम् अपरं ब्रह्म एनान् गमयति अमानव पुरुषः इति बादरिराचार्यो मन्यते। भवतु। तत्र संशयः कुतः आगतः इत्युक्तौ तत्र ब्रह्मवाचकः नाम परब्रह्मवाचकः ब्रह्मशब्दः श्रूयते, गतिश्च श्रूयते। इदानीं परब्रह्मप्राप्तौ गतिर्नास्ति इति प्रसिद्धम्। अत्र तु गतिः श्रूयते। एवञ्च ब्रह्मगमयति इति ब्रह्मशब्दश्च वर्तते। अतः अत्र ब्रह्मशब्देन अपरं ब्रह्म ग्राह्यं वा परं ब्रह्म ग्राह्यं वा इति संशयः। तत्र बादरिः आचार्यः एवं वदति। तत्र कार्यमेव सगुणं ब्रह्म एनान् गमयति। तत्र गम्यं किं वर्तते इत्युक्तौ
सगुणं ब्रह्मैव तत्र गम्यं गम्यत्वेन तत्र अभिप्रेतम् न तु परं ब्रह्म कुतः अस्य गत्युपपत्तेः अस्य हि कार्यब्रह्मणः गन्तव्यत्वम् उपपद्यते प्रदेशवत्वात् न तु परस्मिन् ब्रह्मणि गन्तृत्वं गन्तव्यत्वं गतिर्वा अवकल्पते सर्वगतत्वात् प्रतिगात्मत्वाच्च गन्तॄणाम् अयं मुख्यः हेतुः वर्तते परब्रह्मणि गन्तव्यत्वं वा गतिर्वा गन्तृत्वं वा त्रयमपि न सम्भवति त्रिपुटी इत्युच्यते खलु यः गच्छति या च गतिः यच्च गन्तव्यं तत् त्रितयमपि परब्रह्मविषये न भवति भवतु तत्सर्वं भवतु शुद्धत्वात् इत्यादिकं सर्वं ब्रह्म सर्वात्मकं परब्रह्म सर्वात्मकं सर्वव्यापकं च सर्वात्मकं सर्वव्यापकं सर्वव्यापकं चेत् नाम सर्वत्र वर्तते चेत् कुत्रचित् गत्वा गन्तव्यमिति कुतः इदानीं आचार्याः पाठशालायाम् आगत्य उपस्थिताः तत्रैव सन्ति आचार्याः इदानीं तत्र अहं बहिर्गत्वा आचार्यं मिलामि इति कश्चन वदति वा तत्र शिष्यः आगत्य अहं बहिर्गत्वा आचार्यं मिलामि आचार्यः अन्तः पाठशालायामेव वर्तते चेत् अन्यत्र गत्वा कुतः मेलनं स्यात् एवञ्च अन्यत्र वर्तते चेत् तदर्थं गतिरपेक्षते तत्रैव वर्तते चेत् तदर्थं गतिः कुतः ब्रह्म सर्वत्र वर्तते अत्र नास्ति इति वक्तुं न शक्यते अतः ब्रह्मप्राप्तौ गतिः कुतः सर्वत्र विद्यमानत्वात् किञ्च अन्यः अन्यार्थं गच्छति शिष्यः गुरुं प्रति गच्छति अथवा एकं मित्रं अपरस्मै मित्राय गच्छति एवञ्च अपरः अपरत्र गच्छति अपरस्मै गच्छति इति वक्तुं शक्यते मदर्थम् अहं गच्छामि नाम मम मेलनाय मया सह मेलनाय अहमेव गच्छामि इति सम्भवति वा तथा वक्तुं न सम्भवति खलु एवञ्च गन्तॄणाम् आत्मत्वाच्च ब्रह्म सर्वात्मकं य एव गन्ता वर्तते तदेव ब्रह्म स एव ब्रह्म य एव गन्ता मुक्तः यः वर्तते स एव ब्रह्म अतः सः अन्यं मिलितुं गच्छति इति वक्तुं न शक्यते एवञ्च सर्वात्मकत्वात् सर्वगतत्वाच्च ब्रह्मणि विषये गतिः नोपपद्यते कार्यब्रह्मविषये तु गतिः उपपद्यते यतः अज्ञानकल्पितः भेदः वर्तते अयम् उपासकः अन्यः उपास्यं सगुणं ब्रह्म उपास्यः सगुणभूतः नाम गुणविशिष्टः ब्रह्मा अन्यः सोऽपि शब्दः अत्र आगच्छति पूर्वमेव वदामि तत्र बुद्धौ स्थापयतु ब्रह्मन् शब्दः नपुंसकलिङ्गे पुल्लिङ्गे उभयत्रापि प्रयुज्यते तत्र पुल्लिङ्गे तावत् ब्रह्मा ब्रह्माणौ ब्रह्माणः इति रीतिः वर्तते शब्दस्वरूपं तथा भवति प्रथमा विभक्तौ कथं ब्रह्मा ब्रह्माणौ ब्रह्माणः इति ब्रह्मा इति दीर्घान्तत्वेन श्रूयते ब्रह्मशब्दः नकारान्तः ब्रह्मशब्दः प्रथमा विभक्तौ नपुंसकलिङ्गौ तु ब्रह्म ब्रह्मणि ब्रह्माणि इतिवत् ब्रह्म इति ह्रस्वान्तत्वेन श्रूयते प्रथमा विभक्तौ एकवचने एवञ्च अत्र किमस्ति सद्यः अग्रे आगच्छति ब्रह्मा इति यत्र पुल्लिङ्गशब्दप्रयोगः तत्र कार्यं ब्रह्म इति ज्ञातव्यं ब्रह्म इति यत्र नपुंसकलिङ्गप्रयोगः नपुंसकलिङ्गशब्दप्रयोगः तत्र तु परब्रह्म इत्येव ज्ञातव्यम् इति अनन्तरम् आगच्छति किञ्च सद्यः कार्यब्रह्मणः देशविशेषः परिमितिः वर्तते नाम तत्रैव सत्यलोके भवति अयं कार्यब्रह्म इति प्रदेशविशेषः वर्तते अतः तेन सह मेलनाय अयं गच्छति इतः गच्छति लोकान्तरं गच्छति इति गतिः कार्यब्रह्मविषये उपपद्यते किञ्च सर्वात्मकत्वमपि तत्र ब्रह्म परब्रह्मवत् नास्ति अविद्याकल्पितः भेदः वर्तते अतः तत्र तस्मिन् विषये कार्यब्रह्मविषये गतिः सम्भवति परब्रह्मविषये गतिर्न सम्भवति अत्र सिद्धान्तेनैव तावद् उपक्रमः तदनन्तरं द्वितीयसूत्रं विशेषितत्वाच्च मध्ये सन्देहः
भवन्ति चेत् पृच्छन्तु, अहं तथा उक्त्वा गच्छामि। विशेषतत्त्वाच्च ब्रह्मलोकान् गमयति, ते तेषु लोकेषु पराः परावतो वसन्ति इति च श्रुत्यन्तरे विशेषतत्त्वात् कार्यब्रह्मविषयैव गतिः इति गम्यते। न हि बहुवचनेन विशेषणं परस्मिन् ब्रह्मणि अवकल्प्यते, कार्ये तु अवस्थाभेदोपपत्तेः सम्भवति बहुवचनम्। ब्रह्मलोकान् गमयति, ते तेषु ब्रह्मलोकेषु पराः परावतो वसन्ति इति। तत्र ब्रह्मलोकेषु इति बहुवचनप्रयोगः वर्तते। परब्रह्म तु एकैव चेत् परब्रह्म गमयति इति वक्तव्यम्। एकवचनप्रयोगः कर्तव्यः। परब्रह्म लोकं गमयति इति वा वक्तव्यं। तत्र परब्रह्म लोकान् इति वर्तते, परब्रह्म लोकेषु इति च वर्तते। एवञ्च अत्र बहुवचनप्रयोगात् कार्यं ब्रह्म इत्येव वक्तव्यं। परमात्मनः परब्रह्मणः एकत्वात् बहुवचनप्रयोगः न सम्भवति। भवतु कार्यब्रह्म अपि एक एव खलु, तत्रापि बहुवचनं कथं सम्भवति इत्युक्तौ अवस्थाभेदात् उपपद्यते। अवस्थाभेदो नाम इदानीं एकैकस्मिन् महाकल्पे एकैकः नूतनः ब्रह्मा आगच्छति। कार्यब्रह्मा नूतनः आगच्छति। कार्यब्रह्मा इत्युक्तौ चतुर्मुखब्रह्मा इति स्वीकरोतु, तथा पुराणेषु प्रसिद्धिः वर्तते खलु। एवञ्च तत्र महाकल्पभेदेन कार्यब्रह्माणः बहवः आगच्छन्ति, तत्र लोकाः अपि भिद्यन्ते। अतः तादृश अवस्थाभेदाद्वा अवस्थान्तरभेदाद्वा कथञ्चित् तत्र बहुवचनप्रयोगः उपपादयितुं शक्यते। परमात्मनि तु विषये बहुवचनं न सम्भवति इति श्रुत्यन्तरे बहुवचनेन विशेषितत्वाच्च कार्यब्रह्मविषया एव गतिः इत्यवगम्यते। कार्ये तु अवस्थाभेदोपपत्तेः सम्भवति बहुवचनं। लोकश्रुतिरपि विकारगोचरायामेव सन्निवेश विशिष्टायां भोगभूमौ आञ्जसि। इतः पूर्वमेव प्रतिपादितं खलु, लोकशब्दः भोगभूमौ प्रसिद्धः। एवञ्च ब्रह्मलोकं गमयति इत्यत्र ब्रह्मलोकं वा ब्रह्मलोकान् इति वा लोकशब्दः तत्रैव उपपद्यते। या भोगभूमित्वेन प्रसिद्धा वर्तते तस्याः एव लोकशब्दप्रयोगः उपपद्यते। एवञ्च अत्र तु नाम कार्यब्रह्मलोकः यः वर्तते तस्य तु भोगभूमित्वं प्रसिद्धम्। अतः तद्विषया एव गतिर्भवतु। विकारगोचरायामेव विकार्यत्वे एव लोकशब्दप्रयोगः तत्र उपपद्यते। गौणी तु अन्यत्र ब्रह्मैव लोकः एष सम्राट् इत्यादिषु अन्यत्र क्वचित् ब्रह्मण्यपि लोकशब्दप्रयोगः वर्तते। नाम ब्रह्मैव लोकः ब्रह्मलोकः इति। नाम तत्र ब्रह्मलोकं अत्र ब्रह्मैव लोकः एष सम्राट् अत्र नास्ति। वाक्यान्तरं क्वचित् वर्तते ब्रह्मलोकः इति वर्तते। अहरहर ब्रह्मलोकं गच्छन्ति इति क्वचित् वर्तते। सुषुप्तिविषये अहरहर ब्रह्मलोकं गच्छन्ति इति वर्तते छान्दोग्ये। इदानीं स्पष्टं वाक्यं बुद्धौ नागच्छति। तत्र ब्रह्मलोकम् इति वर्तते। ब्रह्मलोकम् इत्युक्तौ चतुर्मुख ब्रह्मलोकं सत्यलोकं गत्वा आगच्छति वा प्रतिदिनम् इति विचारं कृत्वा तत्र ब्रह्मैव लोकः ब्रह्मलोकः इति स्वरूपपर्यायत्वेन तत्र लोकशब्दः स्वीकृतः। तत्र तु गौणः भवतु। अत्र तु मुख्ये सम्भवति गौणत्वम् अन्याय्यं खलु, गौणार्थः अन्याय्यः न कल्पनीयः। एवञ्च अत्र लोकशब्देन भोगभूमित्वेन प्रसिद्धः अर्थविशेषः एव गृह्यते, न तु ब्रह्मस्वरूपम् इति। तत्र तु अगत्य गौणः अर्थः ग्राह्यः इति गत्यन्तराभावात्। अधिकरण अधिकर्तव्य निर्देशोऽपि परस्मिन् ब्रह्मणि अनाञ्जसः स्यात्। ते उपासकाः तेषु ब्रह्मलोकेषु पराः परावतो वसन्ति, ब्रह्मलोकेषु वसन्ति इति अधिकरण अधिकर्तव्यता भावः अपरब्रह्मणि उपपद्यते। नाम अपरब्रह्मणः यल्लोकः तस्मिन् लोके सत्यलोके वसति इति चेत् उपपद्यते। तत्र ब्रह्मैव लोकः ब्रह्मलोकः ब्रह्मस्वरूपम् इति चेत् ब्रह्मस्वरूपे वसन्ति
इति अधिकरणाधिकर्तव्यत्वं तत्र न सम्भवति। तत्र किं स्यात्? ब्रह्मणि एकत्वमापन्नाः भवन्ति ज्ञानिनः खलु। ज्ञानिनः ब्रह्मणि एकत्वमापन्नाः, ब्रह्मणि नाम ब्रह्माधिकरणे न वसन्ति, ब्रह्मणा सह एकत्वमापन्नाः वसन्ति। तत्र अधिकरणाधिकर्तव्यभावः न भवति परब्रह्मविषये। अपरब्रह्मविषये तु एवम् अधिकरणाधिकर्तव्य नाम आधाराधेयभावः उपपद्यते। भवतु तस्मात् कार्यविषयमेवेदं वचनम् इति सिद्धान्तः। तत्र शङ्का आगच्छति खलु, पूर्वपक्षः वक्तव्यः, तत्र मध्ये आगतः पूर्वपक्षः। ननु कार्यविषयेऽपि ब्रह्मशब्दः नोपपद्यते। समन्वये हि समस्तस्य जगतः जन्मादिकारणं ब्रह्म इति स्थापितम् इत्यत्र उच्यते। भवतु इदानीं तत्र पूर्वपक्षी पृच्छति मध्ये, भवतु यदि कार्यब्रह्मविषयिणी गतिः तर्हि तत्र ब्रह्मशब्दप्रयोगः न युक्तः स्यात्। यतः ब्रह्म नाम किं स्यात्? तत्र पूर्वमुक्तं खलु, जन्माद्यस्य यतः अथातो ब्रह्मजिज्ञासा इत्युक्त्वा तदनन्तरं जन्माद्यस्य यतः इति तस्य लक्षणमुक्तम्। एवञ्च जगज्जन्मादिकारणं यद्वर्तते तदेव ब्रह्म इति ब्रह्मशब्दार्थः निर्णीतः। एवञ्च ब्रह्म नाम कः स्यात्? परमात्मैव स्यात्, न अतिरिक्तः। एवञ्च ब्रह्मशब्दप्रयोगे सति जन्मादिकारणं मुख्यार्थं विहाय कथम् अन्यः कार्यब्रह्म कथं ग्रहीतुं शक्यते इति तत्र शङ्कायां तत्र समाधानम् उच्यते। सामीप्यात् तु तद्व्यपदेशः इति। तुशब्दः आशङ्काव्यावृत्त्यर्थः। परब्रह्म सामीप्यात् अपरस्य ब्रह्मणः तस्मिन्नपि ब्रह्मशब्दप्रयोगः न विरुध्यते। परमेव हि ब्रह्म विशुद्धोपाधिसम्बन्धं क्वचित् कैश्चित् विकारधर्मैः मनोमयत्वादिभिः उपासनाय उपदिश्यमानम् अपरमिति स्थितिः। नाम तत्र इदं गन्तव्यम्, इदम् अवगन्तव्यं। सामीप्यात् तद्व्यपदेशः नाम परब्रह्म सामीप्यात् तद्व्यपदेशः नाम ब्रह्मशब्देन व्यपदेशः। प्रथमतः इदं बुद्धौ स्थापनीयं। तत्र हिरण्यगर्भब्रह्मा नाम वस्तुतः जीवविशेषः, यद्यपि जीव एव तत्र तादृशस्थितिम् आपन्नः, किन्तु वस्तुतः कार्यब्रह्म ब्रह्मज्ञानी खलु। ब्रह्मज्ञानी इति कृत्वा ब्रह्मैव सञ्जातः। तथापि तत्र अवस्थाविशेषवशात् किञ्चित् भेदेन प्रतिपाद्यमानः दृश्यते, गुणविशिष्टतया प्रतिपाद्यमानः दृश्यते, किञ्चित् कल्पितं स्वरूपं स्वीकृत्य सः दृश्यते। अतः अवस्थान्तरे तदेव शुद्धचैतन्यमेव अवस्थान्तरे वर्तते इति कृत्वा तत्र ब्रह्मशब्दप्रयोगः उपपद्यते। चैतन्यं सर्वत्र एकमेव खलु। तत्र गुणाः यद्यपि भिद्यन्ते तथापि तत्र चैतन्यं सर्वत्र एकमेव इति कृत्वा तत्रापि ब्रह्मशब्दप्रयोगः न विरुध्यते इति। तदेव पश्यतु, तुशब्दः आशङ्काव्यावृत्त्यर्थः। परब्रह्म सामीप्यादपरस्य ब्रह्मणः। सामीप्यं कथम् इत्युक्तौ तस्मिन्नपि परब्रह्म सामीप्यादपरस्य ब्रह्मणः तस्मिन्नपि ब्रह्मशब्दप्रयोगः न विरुध्यते इति अन्वयः, सूत्रार्थः। सामीप्यं कथमिति इदानीम् उच्यते। परमेव हि ब्रह्म विशुद्धोपाधिसम्बन्धं क्वचित् कैश्चित् विकारधर्मैः मनोमयत्वादिभिः उपासनाय उपदिश्यमानम् अपरमिति स्थितिः। नाम तत्र सम्यक् अस्माभिः परिशील्यते चेत् तत्र वस्तुभेदः कोऽपि नास्ति। यतः परमेव ब्रह्म, तत् परं ब्रह्म विशुद्धोपाधिसम्बन्धात् नाम समष्टिबुद्धि उपहितत्वेन, शुद्धमेव ब्रह्म समष्टिबुद्ध्युपहितत्वेन रूपेण मनोमयत्वादिधर्मैः उपासनासौकर्याय उपदिश्यते। तत्र वस्तुस्थितिः न भिद्यते, नाम वस्तु तत्र न भिद्यते, उभयत्र परमेव ब्रह्म, किन्तु तत्र उपाधिभेदात् भेदव्यवहारमात्रम् इति अवगतम्। अतः तत्र ब्रह्मशब्दप्रयोगः उपपद्यते, न विरुध्यते इति। अवगतं खलु? अत्र शङ्का कापि नास्ति। अग्रे गच्छामि।
ननु कार्यप्राप्तौ अनावृत्तिश्रवणं न घटते न हि परस्मात् ब्रह्मणः अन्यत्र क्वचिन् नित्यतां क्वचित् नित्यता संभव क्वचिन् नित्यतां संभावयन्ति न हि परस्मात् ब्रह्मणः अन्यत्र क्वचिन् नित्यतां संभावयन्ति दर्शयति च देवयानेन पथा प्रस्थितानाम् अनावृत्तिम् एतेन प्रतिपद्यमाना इमं मानवमावर्तन् नावर्तन्ते इति तेषामिह पुनरावृत्तिरस्ति तेषाम् इह न पुनरावृत्तिरस्ति तयोर्ध्वमायन् अमृतत्वमेति इति चेत् अत्र ब्रूमः भवतु इदानीं किमुक्तं कार्यब्रह्म विषया गतिः इत्युक्तम् कार्यब्रह्म विषया गतिश्चेत् आगतिरपि स्यात् किन्तु श्रुतौ पुनरावृत्तिः श्रूयते अवगतं खलु परब्रह्म विषयिणी गतिश्चेत् पुनरावृत्तिरपि स्यात् यतः परमात्मस्वरूपं प्राप्तस्यैव अपुनरावृत्तिः अपुनरावृत्तिः इति वेदान्तमर्यादा खलु वेदान्तसिद्धान्ते तथैव उच्यते यः परब्रह्मस्वरूपं प्राप्नोति स एव मुक्तः स एव न पुनरावर्तते इति यदि कार्यब्रह्म नाम इदानीम् इयं गतिः कार्यब्रह्म विषयिणी नाम अचिरादिमार्गेण कार्यं ब्रह्मैव प्राप्नोति तर्हि तत्र अपुनरावृत्तिश्रवणं विरुध्यते इति अपुनरावृत्तिश्रवणं कथं वर्तते इत्युक्तौ तत्र पश्यतु एतेन प्रतिपद्यमानाः इमं मानवमावर्तन् नावर्तन्ते इमं मानवम् आवर्तं नावर्तन्ते ये उपरि गताः अनेन मार्गेण ये उपरि गताः अर्चिरादिमार्गेण ते पुनः अत्र नागच्छन्ति इति तेषाम् इह न पुनरावृत्तिः तेषां पुनरावृत्तिर्नास्ति इह अस्मिन् संसारे तयोर्ध्वमायन् अमृतत्वमेति इति अमृतत्वमपि श्रूयते एवञ्च अत्र इदं सर्वमपि परमात्मन्येव उपपद्यते कार्यब्रह्मणि नोपपद्यते खलु तर्हि कार्यब्रह्मविषयिणी गतिः इति कथं वक्तुं शक्यते इति चेत् तत्र समाधानम् उच्यते इति चेत् अत्र ब्रूमः कार्यात्यये तदध्यक्षेण सः अतः परमभिधानात् इति कार्यात्यये तदध्यक्षेण सः अतः परम् अभिधानात् तत्र आगतं खलु न परिभाषायां ब्रह्मणा सह ते सर्वे सम्प्राप्ते प्रतिसञ्चरे परस्यान्ते कृतात्मानः प्रविशन्ति परं पदम् इत्यागतं खलु स एव विषयः अत्र प्रतिपाद्यते नाम स एव विषयः अत्र प्रतिपाद्यते इति न अत्र यः विषयः उक्तः स एव तत्र श्रूयते नाम पुराणश्लोके एव खलु चिन्ता नास्ति एतैरेव व्यासमुनिभिरेव लिखितम् अतः चिन्ता नास्ति भवतु कार्यब्रह्मलोक प्रलय प्रत्युपस्थाने सति तत्रैव उत्पन्न सम्यक् दर्शनाः सन्तः तदध्यक्षेण हिरण्यगर्भेण सह अतः परं परिशुद्धं विष्णोः परमं पदं प्रतिपद्यन्ते इति इत्थं क्रममुक्तिः अनावृत्त्यादिश्रुत्यभिधानेभ्यः अभ्युपगन्तव्या न हि अंजसैव गतिपूर्विका परप्राप्तिः संभवति इत्युपपादितम् सम्यक् तत्र विचार्य इदम् उच्यते नाम अर्चिरादिमार्गेण यः अपरब्रह्मलोकं गच्छति सः तत्र अपरब्रह्ममुखात् हिरण्यगर्भमुखात् वेदान्ततत्त्वश्रवणं करोति श्रवणं कृत्वा मनननिदिध्यासनादिकं च सर्वं तत्रैव अभ्यस्य ततः नाम तत एव हिरण्यगर्भेण सह तेषां सर्वेषां मुक्तिः नाम तत्रैव ब्रह्मज्ञानं प्राप्य नाम श्रवणमनननिदिध्यासनादि साधनैः ब्रह्मज्ञानं प्राप्य आत्मसाक्षात्कारपूर्वकं ते मुक्ताः भवन्ति यदा हिरण्यगर्भस्य अधिकारपरिसमाप्तौ मुक्तिः भवति तदा तस्मिन्नेव काले तल्लोकवासिनां सर्वेषामपि मुक्तिः भवति इत्यभिप्रायेण इति क्रममुक्त्यभिप्रायेण तत्र अपुनरावृत्तिरुच्यते अवगतं खलु नाम तल्लोकं गतानां
पुनरावृत्तिः कुतो न भवति इत्युक्तौ तत्र ब्रह्मज्ञानं प्राप्य ते क्रमशः मुक्ताः भवन्ति इति कृत्वा तेषां पुनरावृत्तिर्नास्ति इति तत्र प्रतिपाद्यते। नाम यथा परब्रह्मस्वरूपं प्राप्ताः तथा नोच्यते अत्र क्रममुक्तिः उच्यते। सा तु सद्यो मुक्तिः, इयं तु क्रममुक्तिः। अतः अपुनरावृत्तिश्रवणमपि न विरुध्यते कार्यब्रह्मविषये। अत्र एकः विषयः अवगन्तव्यः। अत्र स्थूलतया न भवतु एकं निमेषम्, इदानीम् आगच्छामि। अत्र एकः विषयः सम्यक् अवगन्तव्यः सावधानेन। अत्र स्पष्टं भाष्यादिषु न दृश्यते, किन्तु तत्र तत्र व्याख्यानेषु एवं प्रतिपादितं। नाम तल्लोकवासिनः सर्वेपि मुक्ताः भवन्ति इति नियमः नास्ति। अवगतं? नाम उपासनां कृत्वा, ब्रह्मोपासनां कृत्वा ये तल्लोकं गच्छन्ति, तल्लोकं गताः सर्वेपि मुक्ताः भवन्ति इति वक्तुं न शक्यते। कुतः न शक्यते इत्युक्तौ तत्र ब्रह्मज्ञानं मध्ये वर्तते। नाम येषां ब्रह्मज्ञानम् उत्पन्नं ते एव मुक्ताः भवन्ति इति खलु वक्तव्यं। तल्लोकं गताः सर्वे मुक्ताः भवन्ति इति वक्तुं न शक्यते। यतः ब्रह्मज्ञानम् अवश्यं भवत्येव इति तत्र नियमः कर्तुं न शक्यते। ब्रह्मज्ञानं कदा भवति? नाम साधनसामग्री वर्तते चेत्, नाम सम्यक् श्रवणमननादिकं करोति चेदेव ब्रह्मज्ञानम् आगच्छति। ब्रह्मज्ञानम् आगच्छति चेदेव मुक्ताः भवन्ति। भवतु तर्हि यदि तल्लोकं गतानां केषाञ्चिदेव उत्पन्नब्रह्मसाक्षात्काराणामेव मुक्तिः, इतरेषां मुक्तिर्नास्ति, तर्हि ते पुनरावर्तन्ते इति वक्तव्यम्। तर्हि इदानीम् अपुनरावृत्तिश्रवणं विरुध्यते खलु। नाम केषाञ्चन एव मुक्ताः भवन्ति, अन्ये पुनरावर्तन्ते चेत् न पुनरावर्तते इति अत्र अन्ते च अनावृत्तिशब्दादिति अत्रैव सूत्रे अन्ते वर्तते। अनावृत्तिशब्दाद् अनावृत्तिशब्दादिति इति। एवञ्च अनावृत्तिश्रवणं विरुध्यते खलु इति चेत् तत्र नास्ति। छान्दोग्ये स्पष्टमस्ति, इमं मानवम् आवर्तं नावर्तन्ते, नाम अस्मिन् महाकल्पे न प्रत्यागच्छति इति। अवगतं? नाम यावत्पर्यन्तं ब्रह्मसाक्षात्कारः न भवति तावत्पर्यन्तं तस्य आरक्षणं न लभ्यते मुक्तौ। नाम सः मुक्तिं प्राप्तुं न प्रभवति, सः न योग्यः। महाप्रलयपर्यन्तं तस्य अवकाशः वर्तते। महाप्रलयानन्तरं नाम महाप्रलयकाले यदि तस्य ब्रह्मसाक्षात्कारः नागतः तर्हि अयं मुक्तो न भवति। सः पुनः प्रत्यागच्छति नूतनकल्पान्तरे, नूतने महाकल्पे सः पुनः जीवो तत्र भूलोके आगत्य जीवनं यथावत् जीवति इत्येव वक्तव्यम्। अवगतं खलु? अयं विषयः अवगतः खलु? एवञ्च तल्लोकं गतानाम् उत्पन्नब्रह्मसाक्षात्काराणामेव तत्र मुक्तिः प्रतिपाद्यते इति क्रममुक्त्यभिप्रायेण तत्र अनावृत्तिः उक्ता इति अवगन्तव्यम्। विषयः अवगतः खलु? अग्रे गच्छामि। स्मृतेश्च, स्मृतिरपि एतमर्थम् अनुजानाति। ब्रह्मणा सह ते सर्वे संप्राप्ते प्रतिसञ्चरे परस्यान्ते कृतात्मानः प्रविशन्ति परं पदम् इति। जानन्ति खलु? स्मृतिः नाम श्लोकार्थं जानन्ति खलु? संप्राप्ते प्रतिसञ्चरे नाम एवम् अन्वयः वक्तव्यः। परस्य अन्ते नाम परस्य नाम कार्यब्रह्मणः अन्ते अवसाने प्रतिसञ्चरे समाप्ते महाप्रलये सम्प्राप्ते, प्रतिसञ्चरे नाम महाप्रलये सम्प्राप्ते सति कृतात्मानः नाम साक्षात्कृतात्मानः ये सन्ति ते साक्षात्कृतात्मानः ब्रह्मणा सह कार्यब्रह्मणा सह परं पदं प्रविशन्ति, नाम परब्रह्मस्वरूपं प्रविशन्ति, मुक्ताः भवन्ति इति तत्र अन्वयः। एवञ्च क्रमेणैव तत्र मुक्तिः, न तु साक्षात् मुक्तिः इति अवगम्यते। एवञ्च कार्यब्रह्मविषयिणी गतिः इति उक्तं चेदपि
अनावृत्तिवचनं न विरुध्यते तस्मात् कार्यब्रह्मविषया एव गतिश्रुतयः विषयाः एव गतिश्रुतयः इति सिद्धान्तः कं पुनः पूर्वपक्षमाशङ्क्य अयं सिद्धान्तः प्रतिष्ठापितः साधारण्येन किं भवति प्रथमतः पूर्वपक्षः तदनन्तरं सिद्धान्तः इति भवति किन्तु अत्र प्रथमतः सिद्धान्तः तदनन्तरं पूर्वपक्षः इति अत्र विशेषः सः बुद्धौ स्थापनीयः कं पुनः पूर्वपक्षम् आशङ्क्य अयं सिद्धान्तः प्रतिष्ठापितः कार्यं बादरिः इत्यादिना स इदानीं सूत्रैरेव उपदर्श्यते सः पूर्वपक्षः इदानीम् उपदर्श्यते परं जैमिनिः मुख्यत्वात् इति तत्र जैमिनिशब्दप्रयोगादेव अवगन्तव्यम् अयं पूर्वपक्षः इति साधारण्येन यत्र यत्र जैमिनिशब्दः आगच्छति सः पूर्वपक्षः एव वस्तुतः भवति तत्र पादरीशब्दप्रयोगात् सः सिद्धान्तः इति सुलभतया अस्माभिः अवगन्तुं शक्यते भवतु जैमिनिस्तु आचार्यः स एनान् ब्रह्मगमयति इत्यत्र परमेव ब्रह्म प्रापयति इति मन्यते तत्र परब्रह्मविषयिणी एव गतिः इति मन्यते कुतः मुख्यत्वात् परं हि ब्रह्म ब्रह्मशब्दस्य मुख्यमालम्बनं मुख्यार्थः भवति खलु गौणमपरं मुख्यगौणयोश्च मुख्ये सम्प्रत्ययः मुख्ये सम्प्रत्ययो भवति नाम अयं न्यायः साधारणः अस्ति गौणमुख्ययोर्मध्ये मुख्यार्थः एव ग्राह्यः च ब्रह्मशब्देन मुख्यार्थः परं ब्रह्मैव गृह्यते इति अतः परब्रह्मविषया एव गतिः नाम अर्चिरादिमार्गेण परब्रह्मैव प्राप्नोति इति दर्शनाच्च तयोर्ध्वमायुन्नमृतत्वमेति इति च गतिपूर्वकम् अमृतत्वं दर्शयति अमृतत्वं च परस्मिन् ब्रह्मणि उपपद्यते न कार्ये विनाशित्वात् कार्यस्य स्पष्टमस्ति खलु पूर्वं यद्यद् अस्माभिः चिन्तितं तदेव तयोर्ध्वमायन् अमृतत्वमेति अमृतत्वं श्रूयते अपरब्रह्मविषया गतिश्चेत् अमृतत्वं नावकल्पते तस्य अपरब्रह्मणः विनाशित्वावगमात् अथ यत्रान्यत् पश्यति तदल्पं तन्मर्त्यं यत्र अन्यत् पश्यति यत्र भेदः वर्तते तत् अल्पं मर्त्यं इति अपरब्रह्मविषये मर्त्यत्वम् अवगम्यते श्रुत्या इति वचनात् परविषयैव च एषा गतिः कठवल्लीषु पठ्यते कठवल्लीष्वपि परविषया एव गतिः इति सम्यक् अवगम्यते न हि तत्र विद्यान्तरप्रक्रमः वर्तते अन्यत्र धर्मादिति परस्यैव ब्रह्मणः प्रक्रान्तत्वात् च कठवल्लीषु अन्यत्र धर्मादन्यत्र धर्मादिति सर्वधर्मबहिर्भूतस्य ब्रह्मणः तत्त्वम् उपक्रम्य अन्ते तत्र गतिः श्राव्यते एवञ्च परब्रह्मतत्त्वम् उपक्रम्य गतिश्रवणात् तत्र परब्रह्मविषया एव गतिः इत्यवश्यं वक्तव्यम् इति एतेषाम् अभिप्रायः न च कार्ये प्रतिपत्त्यभिसन्धिः भवतु मुख्यं सूत्रं मुख्यमस्ति किञ्चित् बृहद्वर्तते अतः सम्यक् द्रष्टव्यं विचारोऽपि वर्तते सम्यक् पश्यन्तु न च कार्ये प्रतिपत्त्यभिसन्धिः अपि च प्रजापतेः सभां वेश्म प्रपद्ये इति नायं कार्यविषयः प्रतिपत्त्यभिसन्धिः नामरूपयोर्निर्वहिता ते यदन्तरा तद्ब्रह्म इति कार्यविलक्षणस्य परस्यैव ब्रह्मणः प्रकृतत्वात् यशोऽहं भवामि ब्राह्मणानाम् इति च सर्वात्मकत्वेन उपक्रमणात् न तस्य प्रतिमा अस्ति यस्य नाम महद्यशः इति च परस्यैव ब्रह्मणः यशो नामत्व प्रसिद्धेः सा चेयं वेश्म प्रतिपत्तिः गतिपूर्विका हार्दविद्यायाम् उदिता तदपराजिता पूर्ब्रह्मणः प्रभुविमितं हिरण्मयम् इत्यत्र पदेरपि च गत्यर्थत्वात् मार्गापेक्षता अवसीयते तस्मात् परब्रह्मविषयाः गतिश्रुतयः इति पक्षान्तरम् तावेतौ द्वौ पक्षौ
आचार्येण सूत्रितौ गत्युपभेदः भवतु। एवञ्च न च कार्ये प्रतिपत्त्यभिसन्धिः इति अन्तिमं पूर्वपक्षसूत्रम्। तत्र अ, प्रजापते सभां वेश्म प्रपद्ये इति वर्तते। प्रजापतेः सभां वेश्म प्रपद्ये इत्यत्र वेश्म प्रतिपत्तिः तत्र श्रूयते। इयं वेश्म प्रतिपत्तिः या वर्तते सा वेश्म प्रतिपत्ति प्रथमतः इदं चिन्तनीयं। प्रजापतेः सभां वेश्म प्रपद्ये इत्यत्र वेश्म प्रतिपत्तिः या वर्तते सा परब्रह्मणि उच्यते वा अपरब्रह्मणि उच्यते वा इति। एकं निमिषं तत्र इदमपि वदामि। तत्र एवं वर्तते, तत्र पश्यतु, वाक्यम् एवं वर्तते। आकाशो वै नाम नामरूपयोर्निर्वहिता ते यदन्तरा तद्ब्रह्म तदमृतं स आत्मा प्रजापतेः सभां वेश्म प्रपद्ये यशोऽहं भवामि ब्राह्मणानां यशोराज्ञां यशोविशां यशोऽहमनुप्रापत्सि इति रीत्या तत्र छान्दोग्ये वर्तते। अत्र पश्यतु, आकाशो वै नाम नामरूपयोर्निर्वहिता इति वर्तते। नामरूपयोर्निर्वहिता आकाशः नामरूपयोर्निर्वहिता यः वर्तते तस्य आकाशः इति नाम इति प्रथमतः तदुक्तम्। आकाशो वै नाम नाम आकाशः इति यः प्रसिद्धः सः नामरूपयोर्निर्वहिता इति तत्र उक्तम्। नामरूपयोः निर्वहिता कः, नामरूपकर्ता कः इत्युक्तौ परब्रह्मैव। अधिकरणान्तरे अयं विषयः स्थापितः। नाम अमुमेव वाक्यम् आदाय अधिकरणान्तरे अत्र आकाशस्य परमात्मपरत्वं निर्धारितं खलु। एवञ्च परमात्मना अत्र उपक्रमः सञ्जातः। तदनन्तरं किमस्ति, तद्ब्रह्म तदमृतं स आत्मा इति सर्वं परमात्मैव उच्यते खलु। तदनन्तरं श्रूयते तत्र प्रजापतेः सभां वेश्म प्रपद्ये इति। प्रजापतेः भवतु, तत्र एतावत्पर्यन्तं परमात्मा उक्तः खलु। तदनन्तरं प्रजापतेः सभां वेश्म प्रपद्ये इति मन्त्रः आरभ्यते तत्र। अत्र वेश्म प्रतिपत्तिः या श्रूयते सा वेश्म प्रतिपत्तिः परब्रह्म विषया वा अपरब्रह्म विषया वा इति सद्यः विचारणीयः। तत्र परमात्मनैव उपक्रमात् वेश्म प्रतिपत्तिरपि परमात्म विषया इत्येव वक्तव्यम्। अपरब्रह्म विषया वेश्म प्रतिपत्तिः इति न चिन्तनीयम्। अवगतं खलु। नायं कार्यविषयः प्रतिपत्त्यभिसन्धिः। नामरूपयोर्निर्वहिता ते यदन्तरा तद्ब्रह्म इति कार्यविलक्षणस्य परस्यैव ब्रह्मणः प्रकृतत्वात्। आं सत्यं, सम्यक् अस्ति। एवञ्च परब्रह्मविषयः एव प्रतिपत्त्यभिसन्धिः इति वक्तव्यम्। तदनन्तरं च यशोऽहं भवामि ब्राह्मणानाम् इति वर्तते। ब्राह्मणानां एषः अहं भवामि इति तत्र मन्त्रवर्णः। तत्र यशः शब्दः ब्रह्मणि प्रसिद्धः। अन्यत्र न तस्य प्रतिमा अस्ति यस्य नाम महद्यशः इति। यस्य नाम महद्यशः तस्य प्रतिमा नास्ति इति। कस्य प्रतिमा नास्ति? परमात्मनः प्रतिमा नास्ति। तस्यैव यशः इति नाम। एवञ्च यशः इति परब्रह्मैव प्रसिद्धः इति कृत्वा यशोऽहं भवामि ब्राह्मणानाम् इत्यत्रापि परमात्मैव उच्यते इति अवगम्यते। नाम एवं पश्यतु, प्रजापतेः सभां वेश्म प्रपद्ये इति इत्यतः प्राक् आकाशो वै नाम नामरूपयोर्निर्वहिता इत्यत्र परमात्मैव उक्तः। तदनन्तरं यशोऽहं भवामि ब्राह्मणानाम् इत्यपि परमात्मैव उक्तः। मध्ये परम् अन्यः उच्यते कार्यं ब्रह्म इति कथं वक्तुं शक्यते? तत्र कश्चन मीमांसा न्यायः कश्चन वर्तते, विस्मृतम् इदम्। एवं पश्यन् इदानीमेव बुद्धौ भवतु। नाम उभयत्र इतः ततश्च इतस्ततश्च यस्य लिङ्गं श्रूयते मध्येपि तदेव उच्यते इति वदन्ति।
अङ्गारग्रहणं कुर्वन्ति खलु, तस्य नाम किमपि वर्तते। भवतु तन्न्यायमिति कश्चन न्यायः मीमांसायां प्रसिद्धः। श्वः वदामि तं न्यायस्य नाम किमिति। नाम अस्य प्रजापतेः सभां वेश्म प्रपद्ये इत्यतः प्राक् अनन्तरञ्च परमात्मैव उक्तः इति कृत्वा प्रजापतेः सभां वेश्म प्रपद्ये इत्यत्रापि परमात्मैव उच्यते इत्यवगम्यते। एवञ्च वेश्म प्रतिपत्तिः परमात्म विषया, वेश्म प्रतिपत्तिश्च प्राप्तिश्च गतिपूर्विका इत्येव खलु वक्तव्यं। प्राप्तिः चेत् गतिः अपेक्षते, एवञ्च गत्यर्थं मार्गः अपेक्षते, स च मार्गः अर्चिरादिमार्गः। एवञ्च अर्चिरादिमार्गेण गत्वा परब्रह्म प्राप्नोति इत्येव तत्र अवगन्तव्यम्। न च कार्ये प्रतिपत्त्यभिसन्धिः, परब्रह्मण्येव प्रतिपत्त्यभिसन्धिर्भवति इत्ययं विषयः प्रतिपादितः। सा चेयं वेश्म प्रतिपत्तिः गतिपूर्विका हार्दविद्यायाम् उदिता। हार्दविद्यायां तदपि उच्यते। तदपराजिता पूर्वब्रह्मणः प्रभुविमितं हिरण्मयम् इत्यत्र। नाम गतिपूर्वकं वेश्म प्रतिपत्तिः तत्र नाम वेश्म प्रतिपत्तिः गतिपूर्विका इत्येव प्रतिपादिता तत्र पदेरपि गत्यर्थत्वात्। भवतु। नाम तत्र प्रपद्ये इति वर्तते खलु, तत्र पदगतौ इति खलु धातुः, अञ्च पदधातुना अपि तत्र गतिः अवगम्यते। तस्मात् परब्रह्मविषयाः गतिश्रुतयः इति पक्षान्तरम् इति पूर्वपक्षः। गौतम, प्रथमतः सिद्धान्तपक्षः, तदनन्तरं पूर्वपक्षः अत्र उपस्थापितः, पक्षद्वयम् अत्र उपस्थापितम्। अत्र इदानीं चर्चा आगच्छति। वस्तुतः पूर्वपक्षम् उक्त्वा तदनन्तरं सिद्धान्तः वक्तव्यः खलु। अतः एवम् अवगम्यते, गत्यभावपक्षः पूर्वपक्षः, गतिपक्षः सिद्धान्तपक्षः इति अत्र विचार्यते। इदानीम् अवगम्यते खलु। अत्र अस्माभिः किं प्रतिपादितं? गतिपक्षः पूर्वपक्षः, तद् अनन्तरम् उच्यते। गत्यभावपक्षः सिद्धान्तः, सः पूर्वम् उच्यते इति। तत् कथं वक्तुं शक्यते? पूर्वं यदुच्यते सः पूर्वपक्षः, पश्चात् यः उच्यते सः सिद्धान्तपक्षः इत्येव खलु। एवञ्च गतिपक्षः एव सिद्धान्तः, तथैव स्यात् खलु इति जिज्ञासायां तत्र विचारः क्रियते ईषत्। तावेतौ द्वौ पक्षौ आचार्येण सूत्रितौ, गत्युपपत्यादिभिः एकः, मुख्यत्वादिभिः अपरः। सम्यक्। तत्र गत्युपपत्यादयः प्रभवन्ति मुख्यत्वादीन् आभासयितुं, न तु मुख्यत्वादयः गत्युपपत्यादीन् इति। आद्यः एव सिद्धान्तः व्याख्यातः, द्वितीयस्तु पूर्वपक्षः। तथा नाम मम सिद्धान्तः एवं वर्तते, अतः तदानुगुण्येन सूत्रयोजना क्रियते इति अत्र शङ्कराचार्यैः न प्रतिपाद्यते। अवगतं खलु। मम सिद्धान्तः नाम मह्यं गत्यभावपक्षः रोचते, अतः सूत्रमपि एवमेव मदिच्छानुगुण्येनैव योजयामि इति नोच्यते। तर्हि किमुच्यते? प्रथमं याः युक्तयः उक्ताः, ताः युक्तयः अनन्तरम् उक्तान् हेतून् आभासयन्ति। नाम ये हेतवः प्रबलाः ते सिद्धान्तहेतवः, ये च हेतवः दुर्बलाः ते च पूर्वपक्षहेतवः इत्येव खलु। तथैव वक्तव्यम्। एवञ्च दुर्बलाः हेतवः अनन्तरमुक्ताः, प्रबलाः हेतवः पूर्वमुक्ताः इति कृत्वा पूर्वं सिद्धान्तपक्षः, तदनन्तरं पूर्वपक्षः इत्येव अस्माभिः व्याख्यातः इति अत्र वदन्ति आचार्याः। न हि असत्यपि सम्भवे मुख्यस्यैव अर्थस्य ग्रहणमिति कश्चित् आज्ञापयिता विद्यते। नाम यदि सम्भवः नास्ति, यदि न सम्भवति, तदापि मुख्यार्थः एव ग्राह्यः इति कोऽपि वक्तुं न शक्नोति खलु। इदानीं गङ्गायां घोषः इति वर्तते। गङ्गायां घोषः इत्यत्र गङ्गावृत्तित्वं नाम प्रवाहवृत्तित्वं घोषे न सम्भवति चेदपि तत्र मुख्यार्थः एव ग्राह्यः इति कोऽपि नियन्तुं शक्नोति वा? नैव शक्नोति। एवम् अत्रापि
परब्रह्मविषया गतिर्न सम्भवति चेदपि तत्र ब्रह्मशब्देन मुख्यार्थः एव ग्राह्यः इति कोऽपि नियन्तुं न प्रभवति। अतः मुख्यत्वहेतुः अत्र दुर्बलः वर्तते। आज्ञापयिता विद्यते। परविद्याप्रकरणेऽपि च तत् स्तुत्यर्थं विद्यान्तराश्रय गत्यनुकीर्तनम् उपपद्यते। विश्वङ्गन्या उत्क्रमणे भवन्ति इतिवत्। अत्र अत्र अस्ति खलु, नाम पूर्वं प्रजापतेः सभां वेश्म प्रपद्ये इति। प्रजापतेः सभां वेश्म प्रपद्ये इत्यतः पूर्वं ब्रह्मैव प्रतिपादितं वर्तते, परब्रह्म प्रतिपादितं वर्तते इति कृत्वा प्रजापतेः सभां वेश्म इत्यत्रापि परमात्मैव ग्राह्यः इति वक्तुं न शक्यते। तत्र परब्रह्मविद्यायाः प्रकरणे अपि मध्ये अपरब्रह्मविद्या आनीयते परब्रह्मविद्यायाः स्तुत्यर्थं खलु। यथा अत्र सगुणोपासनायाम् एवमुच्यते, नाम तयोर्धुमायन् अमृतत्वमेति विश्वङ्गन्या उत्क्रमणे भवन्ति। नाम यः उपासकः, यः सगुणोपासकः वर्तते, सः सुषुम्नया नाड्य उपरि भागात् बहिर्गत्वा ब्रह्मरन्ध्रात् बहिरागत्य अमृतत्वमेति। अन्ये तु उपासनारहिताः, ते अन्येभ्यः मार्गेभ्यः बहिर्गच्छन्ति इति। अत्र उपासना प्रकरणे उपासनाफलमेव वक्तव्यम्। अन्ये अनुपासकाः ये उपासनां न कृतवन्तः, ते द्वारान्तरेभ्यः बहिर्गच्छन्ति इति कुतः वक्तव्यम् इत्युक्तौ प्रकृतोपासनायाः स्तुत्यर्थम् अन्योपि विषयः उच्यते। यः सम्यक् पठति सः उत्तीर्णो भवति, यः न पठति सः अनुत्तीर्णो भवति इति उत्तीर्णतायाः स्तुत्यर्थम् अनुत्तीर्णत्वमपि वक्तव्यं भवति खलु। एवमेव एकस्य प्रकरणे अन्यस्यापि स्तुत्यर्थं ग्रहणम् उपपद्यते। नाम प्रकरणिनः स्तुत्यर्थम् अन्यस्यापि प्रकरणबहिर्भूतस्य ग्रहणम् उपपद्यते। एवञ्च अत्रापि परब्रह्मविद्यायाम् अपरब्रह्मणः ग्रहणं कथञ्चित् परब्रह्मविद्या स्तुत्यर्थम् उपपद्यते इति वदन्ति अत्र। तत्र प्रजापतेः सभां वेश्म प्रपद्ये इति तु पूर्ववाक्यविच्छेदेन कार्येऽपि प्रतिपत्त्यभिसन्धिः न विरुध्यते। नाम पूर्ववाक्याद् विच्छेदं कृत्वा अत्र अन्वयः कर्तव्यः। नाम आकाशो वै नाम नामरूपयोर्निर्वहिता तेदन्तरा तद्ब्रह्म तदमृतं स आत्मा, तावत्पर्यन्तमेव एकं वाक्यं समाप्तं। तदनन्तरं नूतनं वाक्यम् आगच्छति, प्रजापतेः सभां वेश्म प्रपद्ये इति। अवगतं खलु? भवतु, तत्र तथैव वर्तते। एवञ्च तत्र वाक्यविच्छेदं कृत्वा, अन्वयासम्भवात् वाक्यविच्छेदं कृत्वा प्रजापतेः सभां वेश्म प्रपद्ये इति प्रतिपत्त्यभिसन्धिः कार्यब्रह्मविषये एव न परमात्मविषये इति वक्तुं शक्यते। तत्र क्लेशः कोऽपि नागच्छति। सगुणेऽपि च ब्रह्मणि सर्वात्मत्वसङ्कीर्तनं सर्वकर्म सर्वकामः इत्यादिवत् अवकल्पते। तस्मात् अपरविषयाः एव गतिश्रुतयः। अवगतं खलु? नाम सगुणेऽपि ब्रह्मणि, नाम तत्र तदनन्तरं प्रजापतेः सभां वेश्म प्रपद्ये इत्येतदनन्तरं सर्वात्मकत्वम् उक्तं। सर्वात्मकत्वं तु परब्रह्मविषये एव सम्भवति खलु इत्युक्तौ सगुणेऽपि ब्रह्मणि सर्वात्मकत्वम् उपपद्यते। सर्वबुद्ध्युपाधिकत्वात् सः सर्वात्मकः सम्भवति। अन्यत्रापि सर्वकर्मा सर्वकामः सर्वगन्धः सर्वरसः इति अन्यत्रापि सगुणविद्योपासना प्रकरणे सर्वात्मकत्वं प्रतिपाद्यते, अतः उपपद्यते। तत्र क्लेशः कोऽपि नास्ति। तस्मात् अपरविषयाः एव गतिश्रुतयः। केचित् पुनः पूर्वाणि पूर्वपक्षसूत्राणि भवन्ति, उत्तराणि सिद्धान्तसूत्राणि इत्येतां व्यवस्थाम् अनुरुध्यमानाः परविषया एव गतिश्रुतीः प्रतिष्ठापयन्ति। तत् अनुपपन्नं गन्तव्यत्वानुपपत्तेर्ब्रह्मणः। अत्र कश्चन विचारः क्रियते, महान् विचारः।
तत्र क्रमशः पठामि, यावत् शक्यते तावत् समाप्य पश्यामः किं भवति इति। तत्र विचारं पश्यामः। अहम् उक्त्वा गच्छामि, प्रश्नः आगच्छति चेत् अवश्यं पृच्छन्तु, तत्र सङ्कोचः मास्तु, मध्ये विच्छेदो भवति इत्यादिकं मा चिन्तयतु। भवतु। तत्र इदानीं चर्चा आरभ्यते। तदनुपपन्नं गन्तव्यत्वानुपपत्तेर्ब्रह्मणः इति। यत् सर्वगतं सर्वान्तरं सर्वात्मकं च परं ब्रह्म, आकाशवत् सर्वगतश्च नित्यः, यत् साक्षात् अपरोक्षात् ब्रह्म, य आत्मा सर्वान्तरः, आत्मैवेदं सर्वम्, आत्मैवेदं विश्वमिदं वरिष्ठम् इत्यादि श्रुति निर्धारित विशेषं तस्य गन्तव्यता न काचिद् उपपद्यते, न हि गतमेव गम्यते। पूर्वमपि अस्माभिः चिन्तितं खलु, सर्वगतत्वात् सर्वात्मकत्वात् अत्र गन्तव्यत्वं नोपपद्यते, गतमेव पुनः गम्यते इति न सम्भवति खलु। इदानीं गृहे विद्यमानः अहं गृहं गच्छामि इति वक्तुं न प्रभवति, पाठशालायां विद्यमानः अहं पाठशालां गच्छामि इति वक्तुं न प्रभवति। तद्वदेव ब्रह्म प्रतिपन्नः अयं जीवः, सर्वदा ब्रह्म प्रतिपन्नः, अहं ब्रह्म प्रति गच्छामि इति वक्तुं न प्रभवति, तथा न सम्भवति। न हि गतमेव गम्यते, अन्यो हि अन्यद् गच्छति इति प्रसिद्धम्, अन्यः अन्यद् गच्छति इति लोके प्रसिद्धम्। ननु लोके गतस्यापि गन्तव्यता देशान्तर विशिष्टस्य दृष्टा, यथा पृथ्वीस्थ एव पृथिवीं देशान्तरद्वारेण गच्छति, तथा अनन्यत्वेपि बालस्य कालान्तर विशिष्टं वार्धकं स्वात्मभूतमेव गन्तव्यं दृष्टं, तद्वत् ब्रह्मणोऽपि सर्वशक्त्युपेतत्वात् कथञ्चित् गन्तव्यता स्यात्, न प्रतिषिद्ध सर्वविशेषत्वात् ब्रह्मणः। भवतु अत्र पूर्वपक्षी मध्ये पृच्छति, नाम अहं पृथिव्यामेव अस्मि खलु, पृथिव्यामेव वर्तमानः अहं कलकत्तानगरविशिष्टं पृथिवीप्रदेशं गच्छामि, पृथिव्यां वर्तमानः अपि अहं किञ्चित् प्रदेशविशिष्टां पृथिवीं गच्छामि इति वक्तुं शक्नोमि खलु। एवञ्च अत्र ब्रह्मणि प्राप्तः अहं, ब्रह्म अत्र प्राप्तं ब्रह्म यद्यपि अत्र, तथापि किञ्चित् प्रदेशविशेषविशिष्टं अथवा किञ्चित् शक्त्यन्तरविशिष्टं ब्रह्म, सः ब्रह्मभागः उपरि कुत्रचित् वर्तते, तं प्रदेशं गच्छामि इति वक्तुं शक्यते खलु। इति एकः, नाम सर्वगतत्व हेतुबाधकः। सर्वात्मकत्वेपि उपपद्यते, ब्रह्म जीवात्मकः, तथापि तस्य गन्तव्यत्वम् उपपद्यते। यथा अहम् इदानीं युवकः अस्मि, युवकः इति चिन्तयतु, तथा मध्ये 30 वयस्कः अहं वार्धक्यं गच्छामि, इति उच्यते। वार्धक्यं गच्छामि इत्यस्य कः अभिप्रायः इत्युक्तौ, किञ्चित् वयोविशेषविशिष्टं देहं प्राप्नोमि, यद्यपि देहं प्राप्तवान् अहमेव देहः, नाम तथा चिन्तयतु, किन्तु तथापि अहं किञ्चित् कालविशेषविशिष्टं देहं प्राप्नोमि इति उच्यते खलु। तद्वत् ब्रह्मणोऽपि तथा वक्तुं शक्यते कथञ्चित् इति। ब्रह्मण्यपि सर्वात्मकत्वेपि सर्वगतत्वेपि गन्तव्यता उपपद्यते इति चेतना विशेष निराकरण श्रुतीनां न प्रतिषिद्ध सर्वविशेषत्वात् ब्रह्मणः सर्वविशेषप्रतिषेधात् इति। तदेव पश्यतु, निष्कलं निष्क्रियं शान्तं निरवध्यं निरन्तरं निरञ्जनम् अस्थूलम् अनन्वह्रस्वमदीर्घं सबाह्याभ्यन्तरो ह्यजः, स वा एष महानज आत्मा अजरः अमरः अमृतः अभयो ब्रह्म, स एष नेति नेत्यात्मा इत्यादि श्रुतिस्मृति न्यायेभ्यः न देशकालादि विशेषयोगः परमात्मनि कल्पयितुं शक्यते। अवगतम्? परमात्मनि देशकालादि विशेषयोगः कल्पयितुं न शक्यते। कुतः? निष्कलं निर्गुणं शान्तम् इति सर्वधर्म प्रतिषेधात्। एवञ्च निर्धर्मके ब्रह्मणि देशविशेषो वा कालविशेषो वा वक्तुं शक्यते वा?
एतादृशप्रदेशविशिष्टां पृथिवीं गच्छामि इतिवत् एतादृश शक्तिविशेषविशिष्टं ब्रह्म गच्छामि इति वक्तुं न शक्यते। ब्रह्मणि सर्वधर्मप्रतिषेधात् कालविशिष्टतयापि तथा प्रतिपादयितुं शक्यते, कालस्यापि प्रतिषिद्धत्वात्। अतः तथा गन्तव्यता वक्तुं न शक्यते। येन भूदेश वयोवस्था न्यायस्य न्यायेन अस्य गन्तव्यता स्यात्। उक्तन्यायेन नाम भूप्रदेश गन्तव्यता वयोविशेष गन्तव्यता न्यायेन ब्रह्मणोऽपि गन्तव्यता भवतु इति वक्तुं न शक्यते सर्वधर्म प्रतिषेधात्। भूयसस्तु प्रदेशावस्थादि विशेषयोगात् भूवयसोस्तु प्रदेशावस्थादि विशेषयोगात् उपपद्यते देशकालादि विशिष्टा गन्तव्यता। तत्र तु भूमण्डलस्य प्रदेशविशेषाः सन्ति, वयसः अपि अवस्थाविशेषाः सन्ति। अतः तं विशेषमादाय तत्र गन्तव्यता प्राप्तस्यैव गन्तव्यता उपपद्यते, किन्तु प्रकृते तु नोपपद्यते। जगदुत्पत्तिस्थितिप्रलय हेतुत्व श्रुतेः अनेकशक्तित्वं ब्रह्मणः इति चेत् न विशेष निराकरण श्रुतीनां अनन्यर्थत्वात् अन्यार्थत्व असम्भवादिति अनन्यार्थत्वात्। उत्पत्त्यादि श्रुतीनामपि समानम् अनन्यार्थत्वम् इति चेत् न तासाम् एकत्व प्रतिपादन परत्वात्। दृष्टान्तैः सतः ब्रह्मणः एकस्य सत्यत्वं विकारस्य च अनृतत्वं प्रतिपादयत् शास्त्रं न उत्पत्त्यादि परं भवितुम् अर्हति। भवतु अत्र मध्ये पृष्टवान् अयं पूर्वपक्षी, भवतु ब्रह्मणि केऽपि धर्माः केऽपि विशेषाः न सन्ति इत्युक्तं खलु, तथा नास्ति। शक्तयः सन्ति। जगज्जन्मादि हेतुत्वं ब्रह्मणः अङ्गीकृतं खलु। जगज्जन्मादि हेतुत्वे तदनुकूल शक्तिमत्वमपि वक्तव्यम्, आं वा न वा? जगज्जन्मानुकूल शक्तिमत्वं, जगत्स्थित्यनुकूल शक्तिमत्वम् इत्यादिकं वक्तव्यं। किञ्च अनेकशक्तिमत्वं ब्रह्मणि वर्तते इत्यङ्गीकृत्य तादृशशक्तिविशेषविशिष्टं प्रदेशं गच्छति इति रीत्या तथा गन्तव्यता वक्तुं शक्यते खलु इति चेत् न अस्थूलमनन्वह्रस्वमदीर्घं निष्कलं निर्गुणं शान्तम् इति इत्यादि विशेषनिषेधश्रुतीनाम् अनन्यार्थत्वात्। नाम अनन्यार्थाः इत्युक्तौ तेषां तत्रैव स्वार्थे तात्पर्यम् अस्ति। अन्यार्थत्वं नाम अन्यत्र तात्पर्यं वर्तते इति, अनन्यार्थत्वं नाम स्वार्थे तात्पर्यम् अस्ति इति। एवञ्च निषेधश्रुतीनां स्वार्थे तात्पर्यम् अस्ति, नाम निर्गुणं निर्धर्मकं ब्रह्म इत्यस्मिन् विषये तेषां निषेधवाक्यानां तात्पर्यं वर्तते। अतः तेषाम् अन्यार्थत्वं कल्पयितुं न शक्यते। शक्तिविशेषं ब्रह्मणि अङ्गीकृत्य, नाम ब्रह्मणि शक्तिविशेष अङ्गीकारे अनन्यार्थक वाक्यानाम् अन्याय्यत्वं स्यात्। भवतु अत्र पुनः पृच्छति, जगज्जन्मादि हेतुत्वबोधकं वाक्यमपि अनन्यार्थमेव। एवञ्च तद्बलात् ब्रह्मणि शक्तिसिद्धिः। इदानीं वाक्यद्वयं वर्तते। एकं तु वाक्यं सर्वनिषेधकम्, अपरं तु वाक्यं जगज्जन्मादि हेतुत्वप्रतिपादनेन शक्तिमत्वप्रतिपादकम्। एवञ्च अनेन वाक्येन नाम जगज्जन्मादि वाक्येन ब्रह्मणः शक्तिमत्वं स्याद्वा, सर्वनिषेधवाक्येन ब्रह्मणः निर्धर्मकत्वं स्याद्वा इति आलोचना क्रियते चेत् सर्वनिषेधकं वाक्यम् अनन्यपरं स्वार्थे एव तात्पर्यकम्। जन्मादिवाक्यं तु सृष्टिप्रतिपादकवाक्यं तु स्वार्थपरं न भवति, एकत्वप्रतिपादन परमेव तत्। परिभाषायाम् उक्तं खलु, साक्षात् द्वैतनिषेधः क्रियते चेत् ब्रह्मणि निषिद्धस्य प्रपञ्चस्य अन्यत्र सत्वं स्यात्। अतः ब्रह्मणः उपादानत्वं प्रथमतः उक्त्वा उपादानादन्यत्र जगत् नैव तिष्ठति इति च प्रतिपाद्य
तत्रैव उपादाने जगतः निषेधे मिथ्यात्वं पर्यवस्यति इति। एवं रीत्या सृष्टिवाक्यैः जगतः मिथ्यात्वप्रतिपादनपूर्वकं ब्रह्मणः एव सत्यत्वं प्रतिपादयितुं सृष्टिवाक्यानां प्रवृत्तिः। एवञ्च सृष्टिवाक्यानां सृष्टौ तात्पर्यं नास्ति, किन्तु अद्वितीये एव ब्रह्मणि तात्पर्यं खलु। एवञ्च सृष्टिवाक्यानां ब्रह्मणि शक्तिमत्वे तात्पर्यं नास्ति, परम्परया तेऽपि ब्रह्मैकत्वबोधकाः एव सन्ति। वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इति न्यायेन ब्रह्मविकारजातं सर्वमपि अनृतं सर्वप्रकृतिभूतं ब्रह्मैव सत्यम् इति वक्तुमेव तत्र सृष्टिः आरभ्यते। अतः तेन ब्रह्मणि शक्तिमत्वं न सिद्ध्यति, एवञ्च निर्धर्मकमेव ब्रह्म इति तत्र स्थितम् एतावता। कस्मात् पुनः उत्पत्त्यादिश्रुतीनां विशेषनिराकरणश्रुति श्रुतिशेषत्वं न पुनः इतरशेषत्वम् इतरासाम् उच्यते। भवतु अत्र पुनः शङ्कते, शङ्कां पुनः पौनःपुण्येन करोति। इदानीं निषेधवाक्यानां प्राधान्यम् अङ्गीकृत्य तच्छेषत्वं सृष्टिवाक्यानाम् इति कुतः सृष्टिवाक्यानामेव प्राधान्यम् अङ्गीकृत्य तच्छेषत्वं निर्धर्मकवाक्यानां निषेधवाक्यानां भवतु, तथा स्यात् खलु इति चेत् तत्र उच्यते विशेषनिराकरणश्रुतीनां निराकाङ्क्षार्थत्वात् न हि आत्मनः एकत्वनित्यत्वशुद्धत्वाद्यवगतौ सत्यां भूयः काचिद् आशङ्का उपजायते पुरुषार्थसमाप्तिबुद्ध्युपपत्तेः। नाम निषेधवाक्यैः प्रतिपाद्यमानम् आत्मैक्यं यदि अवगम्यते इति उक्तं, तत्र स्पष्टम् अवगच्छन्तु। निषेधवाक्यप्रतिपाद्यं यत् शुद्धं चैतन्यं तस्य साक्षात्कारः अनुभवः यदि जातः तर्हि तत्र आकाङ्क्षा कापि नोदेति। तत्र को मोहः कः शोकः एकत्वमनुपश्यतः कः मोहः कः शोकः स्यात्, अन्यत् किमपि नावशिष्यते खलु। अतः आकाङ्क्षा अपि नोदेति। अभयं वै जनक प्राप्तोऽसि विद्वान् न बिभेति कुतश्चन एतं ह वाव न तपति किमहं साधुना करवं किमहं पापमकरवम् इत्यादि श्रुतिभ्यः। तथैव च विदुषां तुष्ट्यनुभवादि दर्शनात् विकारानृत अभिसन्ध्यपवादाच्च। भवतु एतावत्पर्यन्तं किं सञ्जातं? निषेधश्रुतीनां प्राधान्यं कुतः वक्तव्यम् इत्युक्तौ निषेधवाक्यानां नैराकाङ्क्ष्यं वर्तते। नाम निषेधवाक्यार्थ अवगमानन्तरम् आकाङ्क्षा न भवति, निराकाङ्क्षं वाक्यं प्रमाणम् इति मीमांसा न्यायः। आकाङ्क्षा न स्यात्, साकाङ्क्षं वाक्यम् अप्रमाणं भवति, निराकाङ्क्षं वाक्यं प्रमाणम्। एवञ्च निषेधवाक्यं निराकाङ्क्षम् इति कृत्वा तदेव स्वार्थे प्रमाणम् इति वक्तव्यम्। एवञ्च विकारानृत अभिसन्ध्यपवादाच्च, नाम अन्यत् विकारजातं यः पुनः पुनः तं विषयं स्मरति सः मृत्योः मृत्युं गच्छति इति अपवादः श्रूयते। तत्र पश्यतु, मृत्योः स मृत्युम् आप्नोति य इह नानेव पश्यति, य इह ब्रह्मणि नानेव भेदविशिष्टमिव पश्यति ब्रह्म सः मृत्योः मृत्युम् आप्नोति, नाम पुनः पुनः मरिष्यते इति। मरणं प्राप्नोति, पुनः जन्म, पुनः मरणं, पुनः जन्म इति संसारचक्रे एव अटति इति। इत्यादि श्रुतिभ्यः। अतः न विशेष निराकरणश्रुतीनाम् अन्यशेषत्वम् अवगन्तुं शक्यते। अन्यशेषत्वं कदा स्यात्? इदं नष्टाश्वदग्धरथन्यायः श्रुतः खलु। नाम तत्र अरण्ये द्वौ गच्छतः, तत्र एकस्य नाम रथेनैव गच्छतः द्वौ पुरुषौ, एकस्य कथञ्चित् रथं दग्धम्, अश्वाः सन्ति, अपरस्य तु
रथमस्ति किन्तु अश्वाः निवृत्ताः गताः अथवा मृताः इदानीं केवल अश्वेन अयं न गच्छति न गन्तुं शक्नोति तत्र राज्ञः सौकर्यम् अपेक्षितं खलु अतः एकस्य अश्वः वर्तते रथं नास्ति इति कृत्वा रथाकाङ्क्षा वर्तते अपरस्य तु रथमस्ति किन्तु अश्वः नास्ति इति कृत्वा अश्वाकाङ्क्षा वर्तते इति परस्पर आकाङ्क्षा सद्भावात् उभौ मिलित्वा परस्परसाहाय्येन बहिर्गच्छन्ति इति नष्टाश्वदग्धरथन्यायः इति वदन्ति एवमेव वाक्यानामपि योजना भवति मीमांसान्याये उच्यते खलु ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्र ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्र फलं श्रूयते यागः श्रूयते किन्तु कथं कर्तव्यमिति न श्रूयते अन्यत्र प्रयाजादिवाक्ये कथं कर्तव्यमिति श्रूयते किन्तु फलं किमिति न श्रूयते एवञ्च एकत्र फलाकाङ्क्षा अपरत्र इति कर्तव्यताकाङ्क्षा वर्तते इति कृत्वा वाक्यद्वयं मिलित्वा एकं भवति एवञ्च साकाङ्क्षावाक्यस्यैव साकाङ्क्षमेव वाक्यं वाक्यान्तरेण सह एकवाक्यं भूत्वा अन्यार्थकं भवति अन्यत्र तात्पर्यं स्यात् किन्तु प्रकृते निराकाङ्क्षमिदं वाक्यं निषेधवाक्यं विशेषनिराकरणवाक्यम् अतः अन्यशेषत्वम् अत्र वक्तुं न शक्यते न वक्तव्यम् अपेक्षा नास्ति स्वार्थे एव अस्य तात्पर्यं वर्तते नैवम् उत्पत्त्यादिश्रुतीनां शक्य एवञ्च अतः न विशेषनिराकरणश्रुतीनाम् अन्यशेषत्वम् अवगन्तुं शक्यते नैवम् उत्पत्त्यादिश्रुतीनां निराकाङ्क्षार्थप्रतिपादन सामर्थ्यमस्ति भवतु अत्रापि निराकाङ्क्षमेव वाक्यम् श्रुतिवाक्यस्यापि निराकाङ्क्षत्वं वर्तते चेन्न प्रत्यक्षन्तु तासाम् अन्यार्थत्वं समनुगम्यते तथा हि तत्रैतत् शुङ्गमुत्पतितं सौम्य विजानीहि नेदममूलं भविष्यति इति उपन्यस्य उदर्के सतः एव एकस्य जगन्मूलस्य विज्ञेयत्वं दर्शयति यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्म इति च तत्र किमस्ति तत्रैतत् शुङ्गमुत्पतितं सौम्य विजानीहि नेदममूलं भविष्यति नाम यत्र उत्पत्तिः उच्यते तत्र मूलमपि किञ्चित् स्यात् तस्य अन्वेषः कर्तव्यः इति तत्र पश्यतु तत्र एतत् शुङ्गम् उत्पतितं शुङ्गं नाम कार्यम् उत्पतितम् उत्पन्नं तत्र एकं कार्यम् उत्पन्नं हे सौम्य विजानीहि जानातु नेदं कार्यम् अमूलं भविष्यति मूलरहितं सत् किञ्चित् कार्यं नाम नैव भवति अतः इदं कार्यमिति कृत्वा अस्य मूलं किम् इति अन्विष अन्वेषं कुरु इति तत्र वदति एवञ्च सृष्टिप्रतिपादकवाक्यानां साकाङ्क्षत्वं स्वयं श्रुतिरेव ब्रवीति एवञ्च अन्यत्रापि पश्यतु यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभिसंविशन्ति इति सृष्टिप्रतिपादकं वाक्यं खलु तदनन्तरं किमस्ति यत् प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्म यत् प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व इति ब्रह्मज्ञानशेषत्वं सृष्टेः उपन्यस्यति श्रुतिः तत्र खलु एवम् उत्पत्त्यादिश्रुतीनाम् ऐकात्म्यावगति परत्वात् न अनेकशक्तियोगः ब्रह्मणः एवञ्च सृष्टिप्रतिपादकं वाक्यम् अन्यपरं नाम ब्रह्मात्मैक्यपरं विशेषनिराकरण वाक्यं तु अनन्यपरं स्वार्थे तात्पर्यं वर्तते अतः अनन्यपरत्वाभावात् अत्र ब्रह्मपरत्वं नाम ब्रह्मणः निर्धर्मकत्वमेव सिद्ध्यति सर्वशक्तिमत्वं ब्रह्मणि न सिद्ध्यति इति तत्र योजना तद्व्याख्यातं स्पष्टो ह्येकेषाम् इत्यत्र तत्पूर्वमेव अयं विचारः अतश्च गन्तव्यत्वानुपत्तिः न तस्य प्राणा उत्क्रामन्ति ब्रह्मैव सन् ब्रह्माप्येति इति च परस्मिन् ब्रह्मणि गतिं निवारयति तद्व्याख्यातं स्पष्टो ह्येकेषाम् तत्र पूर्वमागतं खलु
प्रतिषेधादिति चेन्न शारीरादिति एवञ्च उत्क्रान्तिप्रतिषेधः नाम शरीरात् प्राणानाम् उत्क्रान्तिप्रतिषेधम् उक्त्वा ब्रह्मज्ञानिनः उत्क्रान्तिर्नास्ति इति प्रतिषेधात् उत्क्रान्तेः प्रतिषेधात् गतिरपि नास्ति इति पर्यवस्यति इति पूर्वमेव अस्माभिः व्याख्यातम् गतिकल्पनायाञ्च गन्ताजीवः गतिकल्पनायाञ्च गन्ताजीवः गन्तव्यस्य ब्रह्मणः अवयवः विकारः अन्यो वा ततः स्यात् अत्यन्तदादात्म्ये गमनानुपपत्तेः खलु इदानीं गतिकल्पना यदि स्यात् तर्हि ब्रह्मैव जीवः इति वक्तुं न शक्यते ब्रह्मणः अवयवः इति वा ब्रह्मणः विकारः जीवः इति वा कथञ्चित् ब्रह्म भिन्नः इति वा वक्तव्यम् अत्यन्त अभेदे गतिरेव न सम्भवति खलु यद्येवं ततः किं स्यात् भवतु जीवः ब्रह्मविकारः भवतु ब्रह्म अवयवः इति भवतु तेन किं स्यात् इति पूर्वपक्षी पृच्छति यद् एकदेशः तेन एकदेशिनः नित्यप्राप्तत्वात् न पुनर्ब्रह्मगमनम् उपपद्यते एकदेशित्वकल्पना च ब्रह्मण्यनुपपन्ना निरवयवत्वप्रसिद्धेः भवतु यदि ब्रह्मणः अवयवः जीवः नाम ब्रह्मणि एकः भागः जीवः इति यदि स्वीक्रियते तर्हि नित्यप्राप्तः सः इदानीं वृक्षावयवः वृक्षं न प्राप्तः इति वक्तुं शक्यते वा वृक्षावयवरूपः शाखाविशेषः वृक्षं सदा प्राप्त एव भवति एवञ्च ब्रह्मावयवभूतः जीवोऽपि ब्रह्मप्राप्त एव भवति सदा अतः गतिः न सम्भवति किञ्च जीवस्य ब्रह्मावयवत्वं नोपपद्यते कुतः ब्रह्मणः अवयवनिराकरणात् निष्कलं कला नाम तत्र अवयवः निष्कलम् इति अवयवनिराकरणात् निरवयवत्वप्रसिद्धेः विकारपक्षेऽपि एतत् तुल्यं विकारेणापि विकारिणः नित्यप्राप्तत्वात् विकारः सदा विकारिणं प्राप्त एव भवति इदानीं घटः विकारः विकारिणं मृद्विशेषं सदा प्राप्त एव भवति न हि घटः मृदात्मतां परित्यज्य अवतिष्ठते परित्यागे वा अभावप्राप्तेः मृदं परित्यज्य मृत्स्वभावतां परित्यज्य घटः न तिष्ठति खलु एवं जीवोऽपि ब्रह्मविकारः सन् ब्रह्म विहाय न तिष्ठति ब्रह्मस्वरूपताम् एवञ्च अस्मिन्नपि पक्षे विकारपक्षेऽपि ब्रह्मप्राप्तिः न घटते विकारावयवपक्षयोश्च तद्वतः स्थिरत्वात् ब्रह्मणः संसारगमनमपि अनवक्लिप्तम् किञ्च पक्षद्वयेऽपि किं स्यात् विकारपक्षे अवयवपक्षे च ब्रह्मणः स्थिरत्वात् गमनमपि अनवक्लिप्तं स्यात् इदानीं द्वयं स्यात् संसार एव न स्यात् अथवा संसारः नैव गच्छति नाम संसारं संसृति मोक्षः अपि कदा न स्यात् पक्षद्वयेऽपि अतः पक्षद्वयमपि न युक्तम् भवतु तर्हि अत्यन्तभिन्नः जीवः इत्येव स्वीकुर्मः अवयवः मास्तु अंशः इति मास्तु किमपि मास्तु अतिरिक्तः जीवः ब्रह्म व्यतिरिक्तः अथ अन्य एव जीवः ब्रह्मणः सः अणुः व्यापी मध्यमपरिमाणो वा भवितुमर्हति व्यापित्वे गमनानुपपत्तिः मध्यमपरिमाणत्वे च अनित्यत्वप्रसङ्गः भवतु ब्रह्मभिन्नश्चेत् सः अणुर्वा व्यापी वा मध्यमपरिमाणो वा तत्र प्रथमतः व्यापित्वे गमनानुपपत्तिः व्यापकः जीवः गन्तुं न प्रभवति मध्यमपरिमाणत्वे अनित्यत्वप्रसङ्गः यद् मध्यमपरिमाणं तद् अनित्यमिति व्याप्तिः अणुत्वे कृत्स्नशरीरवेदनानुपपत्तिः पूर्वमेव तृतीयाध्यायी परिसमाप्तो अयं विषयः आगतः अणुश्चेत् सकलशरीरव्यापि सुखदुःखाद्यनुभवः तस्य न स्यात् यतः एकदेशे एव तिष्ठति इदानीं एकदा एव पादयोः जलस्पर्शात् शीतत्वम् अनुभूतम् उपरि च उष्णवशात् सूर्यकिरणवशात् उष्णता अनुभूयते इदानीम् एकस्मिन्नेव काले शीतता उष्णता इति उभयानुभवः न स्यात् यथा जीवः पादेषु वा पादयोर्वा तिष्ठते पादयोर्वा वर्तते इति वक्तव्यम्
अथवा शिरोदेशे वा वर्तते इति वक्तव्यं। सर्वाङ्गे एकस्मिन्नेव काले सर्वत्र देहे तिष्ठति इति वक्तुं न शक्यते अणुत्वादेव। अतः अणुत्वपक्षोऽपि निराकृतः पूर्वम्। इत्यादि शास्त्र किमस्ति प्रतिषिद्धे च अणुत्वमध्यमपरिमाणत्वे विस्तरेण पुरस्तात्। पूर्वमेव तत्र उत्क्रान्ति गत्युत्क्रान्ति अधिकरणं किमपि वर्तते तत्र तद्गुणसारत्वादिति सिद्धान्तसूत्रं भवति तत्र द्वितीयाध्याय तृतीयपादे वा द्वितीयपादे वा कुत्रचित् तत्र विस्तरेण अणुत्वनिराकरणं कृतं मध्यमपरिमाणनिराकरणं च कृतं तत्र भवतु। परस्माच्च अन्यत्वे जीवस्य तत्त्वमसि इत्यादि शास्त्रबाधप्रसङ्गश्च एवञ्च अत्यन्तभिन्नश्चेत् ब्रह्मणः तर्हि तत्त्वमसि इति वाक्यवैयर्थ्यमपि स्यात्। विकारावयव पक्षयोरपि समानोऽयं दोषः। विकारावयव पक्षयोरपि तत्त्वमसि इति वाक्यविरोधः आगच्छत्येव। विकारावयवयोः तद्वतः अनन्यत्वाद् अदोषः इति चेत् विकारः नाम घटः मृदपेक्षया अनन्यः। अतः तत्र तत्त्वमसि इति शास्त्रम् उपपद्यते खलु इति चेत् न मुख्यैकत्वानुपपत्तेः मुख्यमेकत्वं नोपपद्यते। घटः मृद्विकारजातः एवञ्च विकारत्वेन रूपेण घटत्वेन रूपेण मृद्विलक्षणः आगच्छति, तत्र भेदोऽपि आगच्छति। अत एव अत्र एतैः वाचस्पतिमिश्रैः तत्र प्रतिपादितं विकारविकारिणोः भेदाभेदौ उभावपि भवतः भेदाभेदयोः सत्त्वात् तत्र शुद्धैकत्वं मुख्यमेकत्वं नैव सम्भवति तत्र। सम्यक्। अतः विकारावयवपक्षयोरपि समानोऽयं दोषः। विकारावयवयोः तद्वतः अनन्यत्वात् अदोषः इति चेतना मुख्यैकत्वानुपपत्तेः। सर्वेष्वेतेषु पक्षेषु अनिर्मोक्षप्रसङ्गः संसार्यात्मत्व अनिवृत्तेः निवृत्तौ वा स्वरूपनाशप्रसङ्गः ब्रह्मात्मता अनभ्युपगमाच्च। एते दोषाः सर्वेषु पक्षेषु सम्भवत्येव। सर्वेषु पक्षेषु अनिर्मोक्षः स्यादेव। अणुरयं जीवः ब्रह्मात्मतां न प्राप्नोति अत्यन्तभिन्नत्वात्। अतः अनिर्मोक्षः स्यादेव। ब्रह्मैक्ये सत्येव मोक्षः स्यात्। तच्च न सम्भवति इति कृत्वा न भवति। संसार्यात्मत्व अनिवृत्तिः निवृत्तौ वा स्वरूपनाश एव स्यात्। इदानीं नाम घटः मुक्तः कदा स्यात् चिन्तयतु। केवलं घटः मुक्तः इति। घटः मुक्तः नाम कदा स्यात्? घटनाशे सति। नाम घटः नष्टः सन् स्वकारणे लीनो भवति। एवमेव जीवोऽपि नष्टः सन् ब्रह्मणि लीनः इति वक्तव्यं। तर्हि जीवनाशानन्तरं कस्य मोक्षः स्यात्? जीवस्य बन्धः अन्यस्य मोक्षः इति वैयधिकरण्यं खलु। एवञ्च मोक्षे सति स्वनाशः स्यात्। स्वनाशे सति कः मुक्तिमिच्छति? कोऽपि नेच्छति। मुक्तिः तथा न वक्तव्या खलु। मुक्तिः विनाशानन्तरं मुक्तिः, स्वस्य आत्मविनाशानन्तरं मुक्तिः इति तु न वक्तव्यम्। अतः पक्षत्रयेपि एते दोषाः सम्भवन्त्येव। स्वरूपनाशादिकं भवत्येव ब्रह्मात्मता अनभ्युपगमात्। यत्तु कैश्चित् जल्प्यते नित्यानि नैमित्तिकानि च कर्माणि अनुष्ठीयन्ते प्रत्यवाय अनुत्पत्तये काम्यानि प्रतिषिद्धानि च परिह्रियन्ते स्वर्गनरक अनवाप्तये भोग्यानि च कर्माणि उपभोगेनैव क्षप्यन्ते इत्यतः वर्तमान देहपातादूर्ध्वं देहान्तर प्रतिसन्धान कारणाभावात् स्वरूपावस्थानलक्षणं कैवल्यं विनापि ब्रह्मात्मतया एवं वृत्तस्य सेत्स्यति। तदसत् प्रमाणाभावात् कैवल्यं विनापि ब्रह्मात्मतया एवं वृत्तस्य सेत्स्यति इति। नाम पूर्वम् नाम इतः पूर्वमेव किं प्रतिपादितं? पक्षत्रयेपि
पक्षत्रयेपि ब्रह्मात्मता वक्तुं न शक्यते। अत्यन्तभेदपक्षे ब्रह्मात्मता नैव सम्भवति। विकारपक्षे वा अवयवपक्षे वा ब्रह्मात्मता नाम स्वरूपनाश एव। अतः ब्रह्मात्मतायाः असम्भवात् अनिर्मोक्षप्रसङ्गः इति तत्र उक्तम्। इदानीम् अत्र कैश्चिदेवं जल्प्यते किमिति, ब्रह्मात्मतां विनैव कैवल्यरूपः मोक्षः उपपद्यते। कथम् उपपद्यते इत्युक्तौ तत्र नाम बहुत्र अयं पक्षः आगतः। अहं किञ्चित् तथा वदामि। अत्र किं वर्तते, प्रथमतः अस्माभिः इदं कर्तव्यं, नित्यनैमित्तिकानुष्ठानं कर्तव्यं। नित्यनैमित्तिकानुष्ठानेन किं भवति, प्रत्यवायपरिहारः भवति। काम्यकर्म त्यागः कर्तव्यः, तेन नूतनः पुण्यविशेषः नागच्छति। किञ्च प्रतिषिद्धवर्जनमपि कर्तव्यं, तेन पाप्मविशेषः नागच्छति। एवञ्च नूतनः पुण्यविशेषः नागच्छति। नाम पुण्यपापयोः नूतनयोः अभावः विद्यमानस्य उपभोगेनैव नाशः। एवञ्च अन्ततो गत्वा कर्म निःशेषं नश्यति, कर्म इव न भवति। विद्यमानस्य उपभोगेन नाशः, नूतनं तु नैव आगच्छति। यतः काम्यं कर्म न करोति, प्रतिषिद्धमपि न करोति, तदा केवलात्मरूपेण अवस्थानं कैवल्यं तस्य भवति। किञ्च ब्रह्मात्मता नापेक्षते। कर्मराहित्यमात्रेण अस्य कैवल्यरूपः मोक्षः उपपद्यते। केवलीभावस्थितिः, किमपि न भवति, कैवल्यम् इति तादृशः मोक्षः अस्य उपपद्यते ब्रह्मात्मतां विनैव इति उच्यते। तदसत् प्रमाणाभावात् अयं पक्षः न वक्तव्यः। ऐकभविकवादः इति अस्य नाम। एकस्मिन्नेव भवे मोक्षः इति एते वदन्ति, एवं रीत्या अनुष्ठाने कृते इति भवतु। न ह्येतत् शास्त्रेण केनचित् प्रतिपादितं मोक्षार्थी इत्थं समाचरेदिति कुत्रापि नास्ति। स्वमनीषया तु एतत् तर्कितं, स्वबुद्ध्या कल्पितमिदं। यस्मात् कर्मनिमित्तः संसारः तस्मात् निमित्ताभावान् न भविष्यति। संसारनिमित्तकः नाम कर्मनिमित्तकः संसारः कर्माभावे न भवति इति स्वबुद्ध्या कल्पितमिदं। न च एतत् तर्कयितुमपि शक्यते निमित्ताभावस्य दुर्ज्ञानत्वात्। एवं तर्कबद्धमपि इदं नास्ति। प्रमाणसिद्धं त्यजतु, प्रमाणस्य दूरे एव निराकरणं। तर्कसिद्धमपि इदं न भवति। कुतः? निमित्ताभावः ज्ञातुं न शक्यते। बहूनि हि कर्माणि बहूनि हि कर्माणि जात्यन्तरसञ्चितानि इष्टानिष्टविपाकानि एकैकस्य जन्तोः सम्भाव्यन्ते। तेषां विरुद्धानां युगपद उपभोगा सम्भवात् कानिचित् लब्धावसराणि इदं जन्म निर्मिमते। कानिचित्तु देशकालनिमित्त प्रतीक्षाण्यासते इत्यतः तेषाम् अविशिष्टानां साम्प्रतेन उपभोगेन क्षपणासम्भवात् न यथावर्णित चरितस्यापि वर्तमानदेहपाते देहान्तरनिमित्ताभावः शक्यते निश्चेतुं। कर्मशेषसद्भावसिद्धिश्च भवति। एतावत्पर्यन्तं किं प्रपञ्चितं वाक्येन इत्युक्तौ, निमित्ताभावात् संसाराभावः इत्युक्तं खलु। निमित्ताभावः वक्तुं न शक्यते। कुतः? बहूनि कर्माणि सन्ति। मम इतः पूर्वं मम कियन्ति जन्मानि सञ्जातानि इति वक्तुं शक्यते वा? नैव वक्तुं शक्यते। बहूनि जन्मानि सञ्जातानि, अनादित्वात् संसारस्य बहूनि जन्मानि व्यतीतानि। अतः तासु जन्मसु बहूनि कर्माणि कृतानि अस्माभिः खलु। तत्र किं भवति, मरणकाले कस्यचित् कर्मवृन्दस्य फलोन्मुखत्वात् जीवनमेकम् आरभ्यते। कर्मान्तराणि तु तथैव तिष्ठन्ति, सञ्चितकर्माणि इत्युच्यन्ते। इदानीं
इदं जन्म येन कर्मवृन्देन आरब्धं तत् आरब्धफलं प्रारब्धकर्म इत्युच्यते। तस्यैव उपभोगेन क्षयः भवति। सञ्चितं कर्म यद्वर्तते तत् तथैव अन्तः तिष्ठति। यतः इदानीं मम बैग् मध्ये बहूनि कर्माणि सन्ति। एकं कर्म पशुजन्म दातुम् इच्छति, एकं कर्म देवशरीरं दातुम् इच्छति, अपरं जन्म मनुष्यशरीरं दातुम् इच्छति। एवं रीत्या बहूनि कर्माणि विरुद्धफलानि तिष्ठन्ति। तेषां सर्वेषाम् एकदा उपभोगः न सम्भवति खलु। अहं मनुष्यः सन् कथं सिंहजन्म अनुभवामि, पशुजन्म वा पशुवन्तरजन्म वा देवजन्म वा कथम् अनुभवामि, नैव सम्भवति। अतः एकस्मिन् जन्मनि एकस्यैव कर्मवृन्दस्य प्रारब्धकर्मणः नाशः, इतरेषां कर्मवृन्दानां तथैव अवस्थितिः, तेषां कालान्तरे एव क्षपणं वक्तव्यम्। एवञ्च एकस्मिन्नेव भवे एकस्मिन्नेव जन्मनि सर्वकर्मनाशपूर्वकं मोक्षः कैवल्यम् इति वक्तुं नैव शक्यते। कर्मशेषसिद्धिश्च तद्य इह रमणीयचरणाः ततः शेषेण इत्यादि स्मृतिभ्यः अवगम्यते। श्रुतिस्मृतिभ्यः तद्य इह रमणीयचरणाः रमणीयां योनिम् आपद्यन्ते। नाम तेषां कर्मशेषः वर्तते। इदानीम् इतः स्वर्गलोकं गच्छन्ति खलु, अग्निष्टोमादिकं सर्वं कृत्वा यद्यत् स्वर्गार्थम् अपेक्षते तत् सर्वं कृत्वा स्वर्गलोकं गच्छन्ति। स्वर्गलोकं गत्वा तत्र कर्मपरिसमाप्ति अनन्तरं कुत्र गच्छन्ति इत्युक्तौ, यदि तेषां पूर्वतनं कर्म तत् प्राग्जन्मसु कदाचित् कृतं कर्म यदि रमणीयमस्ति, शुद्धमस्ति, पुण्यमस्ति तर्हि उत्तमं जन्म प्राप्नोति। यदि दुष्टमस्ति तर्हि दुष्टं जन्म प्राप्नोति, पश्वादि जन्म प्राप्नोति इति तत्र कर्मशेषसद्भावः प्रतिपादितः श्रुतौ। एवञ्च कर्मशेषसद्भावः श्रुत्या स्मृत्या च ततः शेषेण इति स्मृत्या च एकस्मिन्नेव जन्मनि सर्वेषां कर्मणाम् अशेषेण उपभोगेन क्षयः इति तु वक्तुं न शक्यते। अतः तत्र स्पष्टम् अवगच्छन्तु, उपभोगेन सर्वकर्मणां क्षयः इति नैव वक्तुं शक्यते। अवगतं खलु? स्यादेतत्। पुनः मध्ये एवं वदति, सर्वेषां कर्मणाम् उपभोगेन क्षयो मास्तु, किन्तु नित्यनैमित्तिकानि तेषां क्षेपकाणि भविष्यन्ति। नाम प्रारब्धकर्म यद्वर्तते तस्य उपभोगेन क्षयः भवतु, सञ्चितकर्माणि यानि सन्ति तेषां नित्यनैमित्तिक कर्मभ्यः निवृत्तिः भवतु, नाशः भवतु। एवञ्च तथा सति एकस्मिन्नेव जन्मनि मोक्षः उपादयितुं शक्यते, अशेषकर्मनाशः उपादयितुं शक्यते इति चेत् न विरोधाभावात्। सति हि विरोधे क्षेप्यक्षेपकभावः न च जन्मान्तरसञ्चितानां सुकृतानां नित्यनैमित्तिकैः अस्ति विरोधः शुद्धरूपत्वाविशेषात्। इदानीं पुण्यकर्मणां नित्यनैमित्तिककर्मभिः सह विरोधः वर्तते वा? यतः नित्यं नैमित्तिकञ्च कर्म शुद्धरूपम्, पूर्वजन्मकृत पुण्यकर्म अपि शुद्धरूपम्, शुद्धयोः परस्परं विरोधः नास्ति। शुद्धाशुद्धयोः परस्परं विरोधः स्यान्नाम, किन्तु पूर्वकृत पुण्यानां तु नित्यनैमित्तिककर्मभिः नाशः वक्तुं न शक्यते, उभयोः शुद्धरूपत्वेन विरोधाभावात् इति। दुरितानां तु अशुद्धरूपत्वात् सति विरोधे भवतु क्षपणं तथा तत्र स्यान्नाम, किन्तु वस्तुतः तत्रापि न सम्भवति इति अग्रे वदति। न तु तावता देहान्तरनिमित्ताभावसिद्धिः सुकृतनिमित्तत्वोपपत्तेः दुरितस्यापि अशेषक्षपण अनवगमात्। एवञ्च नित्यनैमित्तिकानुष्ठानेन दुरितनाशो भवतु, सुकृतस्य अवशेषः वर्तते खलु, तेन सुकृतेन नूतन पुण्यशरीरस्य उत्पत्तिः स्यात् खलु। अतः एकस्मिन्नेव जन्मनि विना ज्ञानं मुक्तिः इति वक्तुं न शक्यते। किञ्च नित्यनैमित्तिककर्मभिः दुरितानामपि नाशः, सर्वेषां दुरितानां नाशः वक्तुं न शक्यते, तथा प्रमाणाभावात्। पश्यतु, दुरितस्यापि अशेषक्षपण अनवगमात् न च नित्यनैमित्तिकानुष्ठानात्
प्रत्यवायानुत्पत्ति मात्रं न पुनः फलान्तरोत्पत्तिः इति प्रमाणमस्ति। हा, फलान्तरस्यापि अनुनिष्पादिनः सम्भवात्। स्मरति आप हा, भवतु तत्र किमस्ति, किञ्च अत्र मध्ये किञ्चित् प्रतिपाद्यते, नाम द्वयमत्र उच्यते। किमिति? नित्यनैमित्तिकयोः दुरितक्षपणार्थत्वं वर्तते इति प्रायश्चित्तवत् विधानं किमपि नास्ति इत्येकं। किञ्च नित्यनैमित्तिकयोरपि, मम सन्ध्यावन्दनादीनां नित्यानां कर्मणां नैमित्तिकानां कर्मणां तत्र अनुनिष्पादिफलजनकत्वं वर्तते इति सूत्रेषु, आपस्तम्भादिसूत्रेषु प्रतिपादितं वर्तते। एवञ्च तेषां प्रत्यवायाभावमात्रत्वं न वक्तव्यम्, एवमपि वक्तुं शक्यते, नाम फलजनकत्वमपि तेषां वर्तते इति। कुत्रचित् गतम्, एकं निमेषम्। हा, स्मरति हि आपस्तम्भः तद्यथा आम्रे फलार्थे निर्मिते छायागन्धौ अनुत्पद्येते, एवं धर्मं चर्यमाणम् अर्थाः अनुत्पद्यन्ते इति। एवञ्च तत्र किमुच्यते, फलार्थम् आम्रवृक्षः तत्र एकत्र आरोपितः, तत्र केवलं फलमात्रं लभ्यते वा, छाया अपि लभ्यते खलु। एवमेव धर्मं यः अनुतिष्ठति तस्य अर्थाः अपि पृष्ठतः आगच्छन्ति। आ, नाम ज्योतिष्टोमार्थं कर्म कृतवान्, तत्र स्वर्गमेव फलमिति नास्ति, अवान्तरफलमपि तेन लभ्यते। एवं नित्यानाम् अग्निहोत्रादीनां सन्ध्यावदनादीनामपि अनुनिष्पादि किञ्चित् फलं भवत्येव इति आपस्तम्भसूत्राद् अवगन्तुं शक्यते। न च असति सम्यक् दर्शने सर्वात्मना न च असति सम्यक् दर्शने सर्वात्मना काम्यप्रतिषिद्धवर्जनं जन्म जन्मप्रायणान्तराले केनचित् प्रतिज्ञातुं शक्यं, सुनिपुणानामपि सूक्ष्मापराधदर्शनात् संशयितव्यं तु भवति, तथापि निमित्ताभावस्य दुर्ज्ञानत्वमेव। किञ्च सम्यज्ञाने जाते, नाम ब्रह्मात्मता ज्ञानं यदा आगच्छति तदा विवेकः भवति, नाम अयं देहः अन्यः, अहं तु ब्रह्मस्वरूपः अकर्त्रात्मस्वरूपः इति अकर्त्रात्मबोधे जाते तु कर्म असंस्पृश्वित् अश्लेषः इत्युक्तं खलु, कर्म असंश्लेषः भवतु नाम। किन्तु ब्रह्मज्ञाने असति अवश्यं तत्र काम्यप्रतिषेधवर्जनं वक्तुं न शक्यते। कुतः? निपुणानामपि केषाञ्चन सूक्ष्मापराधाः दृश्यन्ते, अतीव प्राज्ञाः तथापि अज्ञात्वा कथञ्चित् तत्र अपराधादिकं कुर्वन्ति, तेन पाप्मा उदेति। अतः तत्र सर्वथा पाप्मक्षयः नित्यनैमित्तिकानुष्ठानेन वक्तुं न शक्यते। विना ब्रह्मज्ञानं काम्यप्रतिषेधवर्जनं सर्वथा वक्तुं न शक्यते। भवतु अत्र स्थापयामः तर्हि। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्काम् शारदां प्रणमाम्यहम्, शारदां प्रणमाम्यहम्।